ये लोग कैसे सुना रहे हैं। चलिए। श्रिया कुरूणामधिपस्य पालनीं प्रजासु वृत्तिं यमयुङ्क्तवेदितुं सवर्णिलिङ्गी विदितसमाययौ युधिष्ठिरं द्वैत्वनेव नेचर कृतप्रणामस्य मयि भुजे जितां सपत्ने निवेदयिष्यत न बिभ्यथे तस्य मनो न हि प्रियं प्रवक्तुमीक्षन्ति मृषाहितैषिणम् द्विषां विघाताय विधातुमिच्छतो रहस्यनुज्ञामनुगम्य बुभृत ससौष्ठवौदार्यविशेषशालिनीं विनिश्चितार्थामिति वाचमाददे क्रियासु युक्तैर्निपचार चक्षुषो न वञ्चनीया प्रभवोऽनुजीविभिः अतोऽर्हसि क्षन्तुं साधु साधु वाहितं मनोहारि च दुर्लभं वच स किं सखा साधुना शास्त्रोदीपं हितान्नय संस्नुते स किं प्रभु सदानुकूलेषु हि कुर्वते रतिं नृपेष्वमात्येषु च सर्वसम्पद निसर्गदुर्बोधं बोधविक्लवा क्व भूपतीनां चरितं क्व जन्तव तवानुभावोऽयमवेदि यन्मया निगूढतत्त्वं नैवात्मविद्विषा विशङ्कमानो भवतः पराभवम् नृपासनस्थोऽपि वनाधिवासिनः दूरोदरच्छदमजितां समीयते नयेन जेतुं जगतिं सुयोधन तथापि जिह्वास भवज्जिगीषया तनोति शुभ्रं गुणसम्पदायस समुन्नयन् भूतिमनार्यसङ्गमाद्वरं विरोधोऽपि समं महात्म कृतादिषड्वर्गजयेन मानवीम् अगम्यरूपां पदवीं प्रपित्सुना विभज्य नक्तन्दिवमस्ततन्दिणा वितन्यते तेनयेन पौरुषम् सखीनिव प्रीतियुजोऽनुजीविनः समानमाना सुहृदश्च बन्धुभिः ससन्ततं दर्शयते गतस्मयः कृताधिपत्यामिव साधुबन्धुता असक्तमाराधयतो यथायथं विभज्य भक्त्या समपक्षपातया गुणानुरागादिव सख्यमिजीवान् न बाधते स्य त्रिगणः परस्परम् निरत्ययं साम्नदानवर्जितं न भूरिदानं विरह्य सत्क्रिया प्रवर्तते तस्य विशेषशालिनीं गुणानुरोधेन विना न सत्क्रिया वसूनि वाञ्छन्न वसीन मन्युना स्वधर्म एतेव निवृत्तकारण गुरुपदिष्टेन रिपौ सुतेऽपि वा निहन्ति दण्डेन सधर्मविप्लवम् विधाय रक्षान् परितपरेतरान् असङ्किताकारमुपैति सङ्गीत क्रियापवर्गेषु नुजीवि सत्कृतान् कृतज्ञतामस्य वदन्ति सम्पदम् अनारतं तेन पदेषु लम्बिता विभज्य सम्यग् विनियोग सत्क्रिया फलन्ति उपाया परिवृतायति रूपेत्यसङ्घसमिवाथ सम्पदम् अनेकराजन्यरथा स्वसङ्कुलं तदीयमास्थान्निकेतनाचिदं नयत्ययुग्मच्छदगन्धिरादितां भृशं निपोपायन्दन्ति नमद सुखेन लभ्यादतकृषिबलैः अकृष्टपच्या इव सस्य सम्पदम् वितन्वती क्षेम अदेव मातृका चिराय तस्मिन् कुर्वच कासति उदारकीर्तेरुदयं दयावत प्रशान्तबाधं दिशतोऽभिरक्षया स्वयं प्रदुग्धस्य गुणैरुपत्सुना वसूपमानस्य वसूनि मेदने महौजसौ मानधनाधनार्चिता धनुर्भृता संयतिलब्धकीर्तय न सङ्घतास्तस्य न भिन्नवृत्तय प्रियाणि वाञ्छन्ते सुविषमितुम् महीभृता सचरितैश्चरैक्रिया सवेदनिशेषमशेषितक्रिया
महोदयैस्तस्य हितानुबन्धुभिः प्रतीयते धातुरिवे हितं फलै न तेन सज्जं क्वचिद्युद्यतं धनु कृतं न वा कोपविजीयमानन् गुणानुरागेण शिरोभिरुह्यते नराधिपैर्माल्यमिवास्य शासनं संयमराज्यं नवयौवनोद्धतं निधाय दुःशासनमिद्धशासनम् मखेष्वखिन्नोऽनुमतः पुरोधसाधिनोति हव्येन हिरण्यरेतसं प्रलीनभूपालमपि स्थिरायति प्रशासदावारिधिमण्डलं भुवः सचिन्तयत्येव भिया स्वदेश्यति अहो दुरन्ता बलवद्विरोधिता कथा प्रसङ्गेन जनैरुदारिता अनुस्मृता खण्डलसूनुविक्रम तवाभिधानाद्यतेन तानन सुदुस्साहान्मन्तपदादिवोरगः तदा सुकतुं त्वयिजीयमुद्यते विधीयतां तत्विधीयमुत्तरं परप्रणीतानि वचांसि चिन्वता प्रवृत्तिसारा खलु माद्यसाङ्गिर इति रयित्वा गिरिमात सत्क्रिये गतेऽथ पत्यौ वनसन्निवासिनाम् प्रविश्य कृष्णासनं महिभुजा तदा चक्षेऽनुजसन्निधौ वच निशम्य सिद्धिं द्विषतामपाकृति ततस्ततस्याभिनयन्तुमचम नृपस्य मन्यु व्यवसायदीपनिरुदा जहारधुपदात्मजागिरः भवाद्दिशेषु प्रमदाजनोदितं भवत्यधीक्षेप इवानुशासनं तथापि वक्तुं व्यवसाययन्ति मां निरस्तनारी समयाधुरादय अखण्डमाखण्डलतुल्यधामभिः चिरं धृता भूपद्भिः स्ववंशजै त्वयात्महस्तेन मदच्युता मतङ्गजेन स्थगिवापवर्जिता व्रजन्ति ते मूढधिया पराभवं भवन्ति मायाविषयेन मायिनम् प्रविश्य हि ग्रन्थिशठास्तथाविधान् असंवृताङ्गात्रिशता इवेशवः गूढानुरक्तानुरक्तसाधनकुलाभिमानी कुलजां नराधिपः परैश्वदन्यकैवापहारयेत् मनोरमा आत्मवधूरिव श्रियं भवन्तमेतर्हि मनस्वी गर्हिते विवर्तमानं न देववत्म कथं न मन्युज्वलयत्युदीरितः समेतरुं शुष्कमिवाग्निरुचिखः अबन्धकोपस्य विहन्तुरापदा भवन्ति वश्या स्वयमेव देयिन अमत्सशून्येन जनस्य जन्तुना न जातहादेन विद्विषादर परिभ्रमलोहितचन्दनोचितः पदात्यन्तरगिरिरेणुरुषितः महारथः सत्यधनस्य मानतं दुनोतिनो कशिदयं मृगोदरः विजित्य प्राज्यमयच्छदुत्तरान् कुरु न कुप्यं वसुवासवोपम सबल्कवान् शासितवाधुनाहरं करोति मन्युं न कथं धनञ्जय वनान्तशय्या कठिनीकृताकृति कचाचितौ विश्वगिवा गजौ कथं त्वमेतौ धृतिसंयमो विलोकयन् सहसेन बाधितुम् इमामहं वेद न ताव किं धियं विचित्ररूपा खलु चित्तवृत्तयः विचिन्तयन्त्या भवदं परापर रुजन्ति चेता प्रस्मं ममादयः पुराधिरूढ शयनं महाधनं विबोध्य श्रेयस्तुतिगीतिमङ्गल अदभ्रदर्भाम् अधिसंयसस्थली जहाजिनिद्रां शिवैः शिवारुत पुरोपनीतं निपरामणीयकं द्विजातिशेषेण यदेतदन्धसा तदद्यते वन्यफलाशिनशिरः परैतिकास्यं यशसा समवपु अनारतं यौ मणिपीठशायिनौ अरञ्जयत राजशिरस्तजामरज
निषीदतस्तौ चरणौ वनेषु ते मृगद्विजालुनशिखेषु बरिषा द्विसन्निमित्ता यद्यं दशातत समूलमुन्मूलयतीव मे मन परैरपर्यासितवीर्यसम्पदा परा भवेयुष्व मानिनाम् विहाय शान्तिं निपधाम तत्पुनः प्रसीद सन्देहि वधाय विद्विषां व्रजन्ति स तु वधूय निष्प्रिया समेन सिद्धि मुन्यो न बुभृतः पुरसराधामतां यशोधना सुदुःसहं प्रापि निकारमिति सम्भवादिशास्यधिकुर्वते रतिं निराश्रयाहन्तहता मनस्विता अथ क्षममेव निरस्तविक्रम चिराय पर्येषि सुखस्य साधनम् विहाय लक्ष्मीपतलक्ष्मकार्मुकं जटाधर संजूदीय पावकं न समयपदक्षणं क्षमं ते निकृतपरेषु परेषु भूतिधाम्नः हरिषविजात्न क्षितिशा विदधति स्वपरि सन्धिदूषणान् विधिसमयनियोगात् उद्दीप्तसङ्घाजीवं शिथिलवशमगाधे मग्नमापत्पयोधौ रिपुतिमिर उदस्योदीयमानन्तिनादौ दिनकृत्म्यो लक्ष्मीस्तु संभेत भूया। और कोई है?